नमो नमः। प्रिय विद्यार्थिनः भवतां सर्वेषाम् अस्यां कक्षायां सुस्वागतम्। अद्य वयं प्रवेशिककक्षायै स्वीकृतं पुस्तकं काव्यकौमुदी इत्यस्य चतुर्थपाठं पठामः। पाठस्य नाम अस्ति विवेकानन्दाष्टकम्। इदानीं वयम् अस्माभिः चतुर्थपाठः प्रारभ्यते। सर्वप्रथम अस्य पाठस्य यः लेखकः अस्ति तस्य परिचयं पठामः। आधुनिकेषु संस्कृत महाकविषु विशिष्ट प्रतिभा संपन्नः श्रीमान डॉक्टर श्रीधर भास्कर वर्णेकर अन्यतमः मन्यते। अयं महाकवि महाराष्ट्र प्रान्ते 1918 ईस्वीय वर्षे जुलाई मासस्य 31 दिनाङ्के नागपुर इत्याख्ये नगरे जनिम् अलभत। अस्य महोदयस्य शिक्षा नागपुर नगरे एव संजाता। अधिगत विद्य अयं महोदय 1941 ईस्वीय वर्षतः 1959 ईस्वी वर्ष पर्यन्तं महाविद्यालयेषु संस्कृत विषयाध्यापक रूपेण कार्यम् अकरोत्। अस्य अर्थात् अस्य पाठस्य लेखकः अस्ति डॉक्टर श्रीधर भास्कर वर्णेकर महोदय। अस्य महाकवेः जन्म महाराष्ट्र प्रान्ते अभवत्, नागपुर नामके नगरे। एषः महोदय साहित्य अकादमी द्वारा विद्वत् सम्मानेन मध्य प्रदेश शासनेन च महाकवि कालिदास पुरस्कारेण सम्मानितो अभूत्। अयं महाकवि संस्कृत साहित्यस्य अभिवृद्धौ महत् योगदानं प्रायच्छत्। अस्य अखिलं साहित्य वैभवं भारतीय भाव परिपूर्णं सुमधुरम्, अत्र सुमधुरम् अस्ति, गेयं सरसं च अस्ति। अस्य प्रमुखा रचना इमाः सन्ति। महाकाव्यं शिवराज्योदयम् अस्ति, खण्डकाव्यानि विभूतिवन्दनं, जवाहरतरङ्गिणी, विनायक वैजयन्ती, रामकृष्ण परमहंसीयं, नाटकं विवेकानंद विजयम, शिवराज्योदयम्। इदानीं श्लोकं पठामः। अस्य पाठस्य अयं प्रथमः श्लोकः अस्ति। अस्मिन् श्लोके शार्दूल विक्रीडितं छन्दो वर्तते। अतः अस्मिन् छन्दसि द्वादशवी सप्तभी च अक्षरै यति भवति। अतः श्लोकस्य इदानीं सस्वरवाचनं कुर्मः। अम्बोदेतर्बारि विमुखो मान्यसमे चातको भाषन्तेतर्वासरेषु च तथा वाचं यम कोकिला गृहन् क्षीरमपास्य नीरसं हंसस्तु वन्द्यो मम जीवाश्लाघतमः स एव भुवने यस्मिन् विवेकपरा। अस्मिन् श्लोके कस्मिन् विषये वर्णनम् अस्ति इति अत्र प्रसङ्गे लिखितः वर्तते यत् अत्र अस्मिन् प्राणिनि सद् असद् विषयकम् अद्भुतं ज्ञानं विद्यते, स प्राणी महाकवे द्रष्टौ सम्मान्यो वर्तते इति वर्णितम्। अर्थात् महाकवे दृष्टौ सम्मान्यः कः अस्ति इति अत्र वर्णनम् अस्ति। इदानीं पदच्छेदं कुर्मः। पदच्छेदस्य तात्पर्य पदविभाजनम्। अम्बोध इतर
इत्यत्र गुणसन्धि अस्ति अम्बोदेतर, अतः पदविभाजनम् अम्बोद इतर। बारी बिंदु विमुख मान्यः सः मे चातकः। बाशन्तेतर इत्यत्र आसीत्, अत्र बाशन्त इतर गुणसन्धि अस्ति, अत्रापि बासरेषु च तथा वाचं यमः कोकिलः गृह्णन् क्षीरम् अपास्य नीरम् अरसम् इत्यत्र वर्णमेलनम् अस्ति, पृथक्करणं करणीयः। अत्र हंसः तु, अत्र तु अस्ति, मम वन्द्यः मम जीवः श्लाघ्यतमः स एव भुवने यस्मिन् परः। तदनन्तरम् अन्वयम्। अन्वय अर्थात तर्कपूर्ण क्रम। सः चातकः मे मान्यः अस्ति इति अस्ति इति पदं पृथक्तः योजनीय। यः अम्बोदेतर वार बिंदु विमुख तथा च भाषन्तेतर वासरेषु वाचं यमः कोकिलः अपि मे मान्य अस्ति इति अपि पृथक्तः। मम तु अरसं नीरसम् अपास्य क्षीरं गृह्णन् हंसः वन्द्य अस्ति। भुवने सह एव जीवः श्लाघ्यतमः यस्मिन् परः विवेकः अस्ति। तदनन्तरं व्याख्यां पश्यामः। सः इति शब्दस्य अर्थः भवति असौ। स इत्युक्ते कः? सः चातकः। चातकः इति शब्दस्य का अर्थः? चातकः इति शब्दस्य अर्थः भवति खगविशेषः, अर्थात् खगस्य नामः। मे अर्थात् मम, कवे लेखकस्य। मम इति कस्य कृते अस्ति? लेखकस्य कृते अस्ति। मान्यः अर्थात् सम्माननीय अस्ति। अम्बोदेतर वारि बिंदु विमुख इति शब्दस्य इति पदस्य इति समस्त पदस्य का अर्थ मेघान्यत् जलकण परांगमुख अस्ति तथा च अर्थात अन्यत् च भाषन्तेतर वासरेषु। भाषन्तेतर वासरेषु इत्युक्ते भवति मधुमास। वसन्तस्य भाव वासन्त इति मधुमास। इतर अर्थात भिन्न, वासरेषु अर्थात दिवसेषु, अर्थात मधुमास भिन्न दिवसेषु। वाचं यमः, वाचं यमः इति शब्दस्य अर्थः भवति मौनव्रती, अर्थात यः न वदति। कोकिलः अर्थात पिकः अपि मे सम्मान्य अस्ति। मम अर्थात मे इति कस्य कृते? लेखकस्य कृते। तु अरसम्, अरसम् इति नरसम्, अरसं रसविहीनं। नीरम् इत्युक्ते भवति पयः। अपास्य अर्थात विहाय, लेप प्रत्यांश पदमस्ति अत्र अपास्य अर्थात विहाय। क्षीरम् अर्थात दुग्धं। गृह्णन् स्वीकुर्वन्। हंस अर्थात मरालः। वन्द्य अर्थात वंदनीय अस्ति। भुवने इत्युक्ते जगति। स एव जीव, स एव जीव अर्थात तादृश एव प्राणी। श्लाघ्यतमः, श्लाघ्यतमः अर्थात प्रशंसनीयः अस्ति। यस्मिन् अर्थात यस्मिन् प्राणिनि जीवे वा परः श्रेष्ठः विवेकः सद्जानम् अस्ति अर्थात विद्यते। एवं प्रकारेण व्याख्या भवति। व्याख्यायां यस्मिन् विभक्तौ पदमस्ति तस्मिन् विभक्तौ एव तस्य पर्यायवाचिनी लेखनीयः भवति। भावार्थं पश्यामः।
अत्र महाकवे अयम अभिप्राय वर्तते। अत्र अस्मिन् श्लोके महाकवे अयम अभिप्राय अयम भावः वर्तते यत् एतादृशः चातकः मम दृष्ट्या सम्मान्य वर्तते। कीदृशः चातकः सम्मान्य वर्तते? यः मेघतः अधिगतान् जलबिन्दून् जलग्रहणे पराङ्मुखो भवति। एवं च वसंत ऋतौ भिन्ने काले मौनव्रती कोकिला कवे कृते विशिष्टो वर्तते। अर्थात वसंत ऋतु अनंतरम कोकिला मौनव्रती भवति, सापि कवे कृते सम्मान्यः वर्तते, सम्माननीयः अस्ति। रसशून्यं जलं विहाय क्षीरं गृह्णन् मराल कवि दृष्ट्या सम्मान्य अस्ति। यह नीर क्षीर अस्ति, यह नीर क्षीर विवेकी अस्ति। का अस्ति? मराला अस्ति, हंस अस्ति। सापि सम्मान्यः अस्ति, सम्माननीय अस्ति। इत्थमेव अस्मिन् जगति स एव एकाकी प्राणी श्रेष्ठः वर्तते, यस्मिन् प्राणिनि उत्तमः विवेकः वर्तते, यस्मिन् सद असद विवेकिनी बुद्धि अस्ति। एतादृश प्राणी विशेष एव कवे मतानुसारम सम्मान्य श्रेष्ठ च अस्ति। अर्थात कवि दृष्टौ सम्मान्य क अस्ति यस्मिन् प्राणिनि सद असद विवेकिनी बुद्धि अस्ति, स एव सम्माननीय प्राणी अस्ति कवि दृष्ट्या। अत्र अस्मिन् श्लोके के सन्ति सम्माननीय? अस्मिन् श्लोके चातकः अस्ति सम्माननीय, अस्मिन् श्लोके कोकिलः अस्ति सम्माननीय, अस्मिन् श्लोके हंसः अस्ति सम्माननीय। एवं प्रकारेण यस्मिन् प्राणिनि सद असद विवेकिनी बुद्धि अस्ति, सह सम्माननीय श्रेष्ठश्च अस्ति। अस्मिन् श्लोके मया पूर्वमुक्तं शार्दूल विक्रीडितं छन्दः वर्तते। इदानीं तृतीयं श्लोकं पठामः। अस्मिन् श्लोके मन्दाक्रान्ता छन्दो वर्तते। अतः सर्वप्रथम अस्य श्लोकस्य सस्वरवाचनं कुर्मः। अस्मिन् छन्दसि चतुर्भि षड्भि तथा सप्तभि अक्षरै यति भवति। सस्वरवाचनं कुर्मः। तेन ध्वस्तं जडमतवतां राज्यमेकातपत्रं सच्चैतन्यं जनगणमना सर्वथा कारितूर्णं धर्मग्लानि प्रवचनमहा मंत्रशक्त्या निरस्ता हेरोच्चैर्नीता भुवि भरत भू वैजयन्ती जयन्ती। एवं प्रकारेण सर्वैः छात्रैः नियमानुसारं सस्वरवाचनं करणीयं। प्रसंगः। अस्मिन् पद्ये स्वामिना विवेकानंदेन अस्मिन् देशे यद् विशिष्ट कार्यं विहितं तस्य वर्णनं कुर्वन् कवि कथयति। अर्थात अस्मिन् श्लोके स्वामी विवेकानंदेन विशिष्ट कार्यं किं कृतम् इति अत्र वर्णनम् अस्ति। इदानीं पदच्छेदं पदविभाजनं। तेन ध्वस्तं जडमतवतां राज्यम एकात पत्रम इति वर्णमेलनम् अस्ति। शत चैतन्यम इति श्चुत् संधि अस्ति इति विभाजनं करणीयं। सत् प्लस चैतन्यम जनगण मनः सर्वथा अकारी इति अत्र दीर्घसन्धि अस्ति। तूर्णम धर्मग्लानि प्रवचन महामंत्र शक्त्या निरस्ता ही उच्चै इति यत्र येण संधि ऋत् अस्ति ऋत् विसर्ग भुवि भारत भू वैजयन्ती जयन्ती। अन्वयं कुर्मः।
अर्थानुसारम तर्कपूर्ण क्रम तेन जड़मतवताम एकात् पत्रम राज्यम ध्वस्तम तूर्णम जनगणमनः सर्वथा सच्चैतन्यम अकारी प्रवचन महामंत्र सत्या धर्मग्लानि निरस्ता ही भुवि जयंती भारत भू वैजयंती जयंती। व्याख्यां पश्यामः। तेन केन तेन इत्युक्ते स्वामिना विवेकानंदेन केन स्वामिना विवेकानंदेन जड़मतवताम जड़मतमताम इति शब्दस्य का अर्थ जड़मत भवति मूर्ख बताम इति अत्र मतु प्रत्यय अस्ति जड़मत प्लस मतु अर्थात अर्थः अस्ति नास्तिक जनानां षष्ठी व्यक्ति बहुवचनम् अस्ति इति अत्रापि षष्ठी व्यक्ति बहुवचनं नास्तिक जनानां ये ईश्वरं यह ईश्वरं न मन्यते से नास्तिक भवति। एकात् पत्रम एकत् छत्रम एक छत्रम राज्यम अर्थात शासनम ध्वस्तम अर्थात निरस्तम तूर्णम अर्थात शीघ्रमेव जनगण मनः अर्थात सर्वेषां जनानां चेतांसि सर्वथा सर्वतो भावेन सच्चैतन्यम इति शब्दस्य अर्थ सद्बोधपूर्णम सद्बोधपूर्णम चेतनापूर्वकम ज्ञानपूर्वकम अकारी अर्थात विहितम कृतम वा प्रवचन महामंत्र सत्या प्रवचन महामंत्र सत्या इति शब्दस्य अर्थ भवति विशिष्ट व्याख्यान प्रदानेन विशिष्ट भाषण प्रदानेन विशिष्ट उपदेश प्रदानेन वा धर्मग्लानि अर्थात कर्तव्य कर्म शून्यता अर्थात धर्मस्य धर्मं प्रति अकर्मण्यताया भावः कर्तव्य कर्म शून्यता निरस्ता अर्थात दूरीकृता ही नूनमेव निश्चयात्मकम भुवि धरायां जयंती विजयशीला भारत भू वैजयंती भारत भूमि विजय पताका भारत भू वैजयंती इति शब्दस्य अर्थः भवति भारत भूमि विजय पताका। एवं प्रकारेण उच्चै अर्थात उन्नतिम नीता अर्थात प्रापिता गृहीता अत्र निरस्ता अर्थात दूरीकृता ही अर्थात नूनमेव भुवि अर्थात धरायां भुवि इति अत्र सप्तमी एकवचने अस्ति इति अत्र धरायाम् अस्ति। जयन्ती इति शब्दस्य अर्थः भवति विजयशीला भारत भू वैजयन्ती इति शब्दस्य अर्थः भवति भारत भूमि विजय पताकः उच्चै अर्थात उन्नतिं नीता अर्थात प्रापिता नी प्रापणे धातु अस्ति कृतः प्रत्यय अस्ति स्त्रीलिंगे नीता भवति। एवं प्रकारेण व्याख्या। सम्प्रति भावार्थं पश्यामः। स्वामिनः रामकृष्ण परमहंसस्य विशिष्ट शिष्य स्वामी विवेकानंद ये लोके नास्तिक जनानां व्याप्तं साम्राज्यम् अध्वंसत् एवं च शीघ्रमेव सर्वविध जनानां चेतांसि सद्जान ज्योतिः प्रज्वालयति स्म। प्रवचन रूप महामंत्र शक्त्याः धर्म विषयकं यद् अज्ञानतमा आसीत् तदपि अध्वसन्त एवं विधा नूनमेव सह अस्यां भूमौ विजयशीलां भारत भूमि पताकां समुन्नताम् अकरोत् इति। अस्मिन् श्लोके भावः अयम् अस्ति यत् स्वामी रामकृष्ण परमहंसस्य ये विशिष्ट शिष्य आसीत् स विवेकानंद आसीत्। विवेकानंदेन अस्मिन् यह नास्तिक जनानां व्याप्तं साम्राज्यम् आसीत् तं साम्राज्यं स्वामी विवेकानंदेन नष्टम् अकरोत् तथा शीघ्रमेव सर्वविध जनानां
चेतांसि सद्जान ज्योति प्रज्वालयति प्रज्वालयत वा तथा उपदेश माध्यमेन धर्म विषयकम मनुष्यैः सह चर्चा कृता तेन कारेण यः अज्ञान आसीत् तम अज्ञानम नष्टम अकरोत्। केन माध्यमेन? प्रवचन रूप महामंत्र शक्त्या अर्थात प्रवचन माध्यमेन। एवं विधा नूनमेव सः अस्यां भूमौ विजयशीलां भारत भूमि पताकां समुन्नताम् अकरोत्। एवं प्रकारेण विवेकानन्दः भूमौ विजयशीलां भारत भूमि पताकां समुन्नताम् अकरोत्। का अकरोत्? विवेकानंद अकरोत्। काम अकरोत्? विजयशीलां भारत भूमि पताकाम् अकरोत् समुन्नताम् अकरोत्। इदानीं व्याकरण टिप्पणी पश्यामः। हि उच्चैर्नीता हि प्लस उच्चै प्लस नीतः इति यणसन्धि तदनन्तरं विसर्गसन्धि। धर्मग्लानि धर्मस्य ग्लानि अर्थात धर्मग्लानि षष्ठी तत्पुरुष समास। अस्मिन् श्लोके मंदाक्रान्तः छन्दो वर्तते। एवं प्रकारेण पाठः संजातः। पुनः मिलामः। धन्यवाद।